शोभनम् इमामेव अमृतभाषां सरलरीत्या अवगन्तुं तस्याश्च कुशलप्रयोगं परिज्ञातुं चलामः संस्कृतशिक्षणकक्षां प्रति। अद्य च तत्र प्रश्नोत्तरीस्पर्धायाः परिणामः। संस्कृतभाषायां नाट्यशास्त्रस्य रचयिता कः अस्ति? भरतमुनिः। भरतमुनिः सम्यक् उत्तरं ददाति। विवेकीवर्गाय प्रश्नः वर्तते, अवन्तिका कस्य नगरस्य प्राचीनं नाम आसीत्? उज्जयिनीनगरस्य। उज्जयिनीनगरस्य सम्यक् वदति। संस्कृते फडक्ना इति शब्दस्य कृते कः शब्दः भवितुं शक्नोति भवतां कृते प्रश्नः? स्पन्दनं। स्पन्दनं सम्यक् उत्तरं वर्तते। कस्य कृते? फडक्ना के लिए। अधुना प्रबुद्धवर्गस्य कृते प्रश्नः वर्तते, जमीदार शब्दः भवति हिन्दीभाषायां, लैंडलॉर्ड इति आङ्ग्लभाषायाम्, अस्य कृते संस्कृते कः शब्दः भवितुं शक्नोति? भूमिपतिः। सम्यक् उत्तरम्। अधुना एषः विवेकीवर्गः, विवेकीवर्गस्य कृते प्रश्नः वर्तते, नुक्कड् इति भवन्ति, तस्य कृते संस्कृते कः शब्दः भवितुं शक्नोति? कोणान्तः। सम्यक् उत्तरं ददाति, कोणान्तः। अधुना यः विजयी वर्तते, विजेता वर्तते, तस्य कृते पुरस्कारः, वदतु कः विजेता वर्तते? तत्र विवेकीवर्गः, विवेकीवर्गः प्रथमः, अस्य कृते पुरस्कारः। विवेकीवर्गः द्वितीयः, प्रबुद्धवर्गः, प्रबुद्धवर्गः पुरस्कारं स्वीकरोति। दर्शकेषु कः वर्तते यस्य कृते? कपिलः। कपिलः आगच्छतु। एषः कपिलः कस्यां कक्षायां पठति? दशमकक्षायां पठति। अस्य कृते पुरस्कारः। सम्यक्। साम्प्रतम् एकं गीतं, संस्कृतं स्मर सात्विको भव, संस्कृतं भज साधको भव, संस्कृतं लिख शिक्षितो भव, संस्कृतं वद संस्कृतो भव, संस्कृतं साहित्यभाषा, संस्कृतं संगीतभाषा, नीतिलोकाचारभाषा, पृथिव्यामपि देवभाषा, संस्कृतं मृदुराष्ट्रियो भव, संस्कृतं तनुवैश्विको भव, संस्कृतं लिख शिक्षितो भव, संस्कृतं वद संस्कृतो भव, संस्कृतं वद संस्कृतो भव।